Jai Shri Krishna. The 14th Dashakam is composed in the Vrittam called Vasanta Tilaka. It has 14 letters in each pada. समनुस्मृततावकाङ्घ्रियुग्मः समनुपङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितन्ते कथयन् सुकन्निनाय समये खलु तत्र गर्धमाज्ञः द्रुहिणच्चाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यम् भगवंस्त्वामयुतं समाश्रिषेवे गरुडोपरि कालमेघकम्रम् विलसत्केलिसरोजपाणिपद्मम् हसितोल्लसिताननम् विभो त्वम् वपुराविष्कुरुषे स्म कर्धमाय स्तुवते पुलकावृताय तस्मै मणुपुत्रीन्द्रयितान्नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवधीरितनारदोपदिष्टः समगात् कर्दममागतिप्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमूसौ भवदर्चननिर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमथ व्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुको न्यवात्सीत् निजभर्तुगिरा भवन्निषेवाणिरतायां हतथेव देवहूत्यां कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात्. Thanks for watching. Let's continue the spiritual journey. Jai Shri Krishna.